भारवस्थोपारवस्थ देवो वस्वमिता प्रापयतु श्रेष्ठतमा जगद्मणे हरिः ॐ हरिः ॐ अग्नारागभीतरे गृह्णानो हव्यदादरे निहोदा सस्य भर्गजी हरिः ॐ हरिः ॐ शन्नो देवी रविश्वज आपो भवन्तु भीतरे संयो रविश्वबन्धुनाः हरिः ॐ हरिः ॐ मुदच्यग्रे व्याहरेत् नमयितु पश्चात् नारायणादेतु परिष्टात् भूमित्येकाक्षरं नमयितु द्वे अक्षरे नारायणादेतु पञ्च अक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदं योगवै नारायणस्याष्टाक्षरं परमध्येति अनपब्रव सर्वमाजुरेति विन्दते प्राजापत्यं राजस्पोषं गौपत्यं ततोऽमृतत्वमस्तुते ततोऽमृतत्वमस्तुतरिति यदेवं वेद इत्युपनिषत् हरकर्माण्याचाराद्यानगृह्यन्तबुधकेन पूर्वपक्षाः पुण्याकेषु कार्याणि यज्ञोपवीतिना अप्रदक्षिणम् इच्छामुङ्गिभावाकं रघुवीरमहाबलं यजेन महता रां तं रामं छत्रावृतारणं तं दृष्ट्वा शत्रुघं तारं महर्षीणां सुखावहं बभूवहरिष्टा वैदेही वत्तारं परिषस्वरे सर्वलोकशरण्यादराघवारमहात्मने निवेदतुमां क्षिप्रं विभीषणमुपस्थितं तासामाभिरभोचौरस्पजमानमुखाम्बुजाः पीताम्बरधरस्तग्वी साक्षान् मन्मथमन्मताः वैकुण्ठेर्भरे लोकेश्या सार्धं जगत्पदीः हास्ते विट्टरचं त्यात्वा भक्तैर्भागवतैः सह ज्योतिं स विट्टर्भवनान् विट्टर्भरान् विट्टर्गिरज्योतिषस्य नद्यः समुद्राश्च सजीव सर्वं यदस्ति यन्नास्ति हि विप्रभर्य मायापि परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामि पुष्करणीतीरे रमजा सहमोदते वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेश समो देवो न भूत न भविष्यति नमस्तस्मै वराहाज लीलजोद्धरते महीं पुरवद्यगदोरस्य मेरुकडगणादते फाल्गुणे मासि पूर्णायामुत्तरक्षेम तु वासरे गोविन्दराजो भगवान् प्रातुरासीन्महामुने पद्मापद्मसरोवध्ये प्रसन्नवधने क्षण प्रातुरासी जगन्नाथं पश्यन्ति प्रियदर्शना भोगिरादगिरिं गत्वा स्वामि पुष्करणीतटे रमते रमजेकान्ते रमणीये श्रियपतिः சென்னால் குடையாம் இருந்தால் திங்காதனமாம் நின்னால் மரவடியாம் நீள்கடலோள் என்னும் புனையாம் மணி விளக்காம் பூம்பட்டாம் புல்கமனையாம் திருமார்கரவு சென்னால் குடையாம் இருந்தால் திங்காதனமாம் நின்னால் மரவடியாம் நீள்கடலோள் என்னும் புனையாம் மணி விளக்காம் பூம்பட்டாம் புல்கமனையாம் திருமார்கரவு त्रिविक्रमस्वचलनाम्बुदस्वरमदीयमोदानमलङ्करिष्यति ॐ अखिलभुवनजन्मस्ते मभङ्गादलीले विनदविविधभूतव्रातरक्षैकदीक्षे श्रुतिशरसि विदीप्ते ब्रह्मणि श्रीनिवासे भवतु मम परस्मिन् से मुषी भक्तिरूपा हरित्राणाय साधूनां विनाशाय चतुष्कृतां धर्मसंस्थापनार्थसम्भवामि युगे युगे श्रीमाधवाङ्गदत्तनित्यसेवा प्रेमाविलासभदाङ्गुसपादभक्तं कामादिरोदकरमात्मभटाश्रितानां रामानुजं जटिपतिं प्रणमाविमूर्धनां शरणमुपगतानां मानभानां सुराणाम् अभयवरदमीसं सच्चिदानन्दरूपं दिनकरशतकोटिप्रख्यकोटिररद्रं दिदिलरितपदाब्जं बाबरे श्रीनिवासम् आदिदेव जगन्नाथपुराणपुरुषोत्तमान् अनन्तदेवदेवेशा नमस्ते गरुडध्वजा श्रीनगर्यां महापुर्यां ताम्रपर्ण्युत्तरे तटे तिन्त्रिणीमूलदाम्ने श्रीसदगोपादमङ्गलं विश्वाराधितवेङ्कटेशवरद श्रीमन्तजापारिधे स्वामिन्नद्भुतचर्यभागपविदं पञ्चाङ्गमागण्यतां सौमुख्यात्मपदीयसन्निधिपवं यः शृण्वतां देहिनाम् आरोग्यादि ममोघसम्पतु तदे कुर्वन्ति सर्वे ग्रहाः अद्योदयशृणतमार्ताण्डमण्डलोदरादि स्वस्ति स्त्रीचान्द्रमाणेन श्रीविलम्बिनामसंवत्सरः दक्षिणाजनं ग्रीष्मऋतुः आषाढमासः आङ्ग्लसंवत्सरं 2018 नेडु जूलै नेल 21वा तेदी
ఆడి నెల ఐదవ తేదీ శనివారము నవమి 28-22 స్వాతి నక్షత్రం 18-55 సాధ్యం నామజాగము 16-22 పరిఘ నామజాగము 57-14 కౌలవ కరణము 28-32 తిరుపతి గోవిందరాజస్వామి అహోబిల మఠముకు వేయించేపు చేయుట భోగ్యం 4-48 రేపటి దినం జూలై నెల 22వ తేదీ ఆది నెల 6వ తేదీ ఆదివారము దశమి 28-47 విశాఖ నక్షత్రం 20-45 శివం నామజోగము 13-50 తైతుల కరణము 5-38 తిరుపతి గోవిందరాజస్వామి జ్యేష్ఠాభిషేక ప్రారంభం భోగ్యం 4-36 పునఃశ్రవణము 7 జూలై నెల 20వ తేదీ ఆది నెల 4వ తేదీ శనివారము నవమి స్వాతి నక్షత్రం సాధ్యం నామయోగం పరికరణం భోగ్యం 4-48 కాలే వర్షతు పర్జన్య పృథివీ సస్యశాలిని దేశోజం క్షోభరహితో బ్రాహ్మణ సంతునిర్భరాః స్వస్తి ప్రజాభ్య పరిపాలయంతాం న్యాయేన మార్గేణ మహిమగేసాః గోబ్రాహ్మణేభ్య శుభమస్తు నిత్యం లోకా సమస్త సుఖినో భవంతు. శ్రీవారి.